आद्यं रंगमिति प्रोक्तं विमानं रंगसमज्ञितं श्रीमुष्णं वेङ्कटाद्रिं च सालग्रामं च नैमिषं तोयाद्रिं पुष्करं शैव नरनारायणाश्रमं पट्टौ मे मूर्तयः सन्ति स्वयं भक्ता महीधरे श्रीवराहस्वामिये नमः। श्रीशुतः श्रीरुद्रमुख निर्णीत मुरारी गुणसद्गता सन्दुष्टा पार्वती प्राह शङ्करं लोकशङ्करं शङ्करं लोकशङ्करं श्रीपार्वती उवाच श्रीमुष्णेशस्य महात्म्यं वराहस्य महात्मनः श्रुत्वा धृतिर्न मे जाता मनः कौतूहलाय श्रीवराहस्वामिये नमः। श्रोतुं दत्तेव माहात्म्यं तस्मात् वर्णय मे पुनः। श्रीशङ्कर उवाच शृणुदेवि प्रवक्ष्यामि श्रीमुष्णेशस्य वैभवं यस्य श्रवणमात्रेण महापापैः प्रमुच्यते। श्रीवराहस्वामिये नमः। सर्वमेषामेव तीर्थानां तीर्थराजो विधीयते। श्रीवराहस्वामिये नमः। नित्यपुष्करिणी नाम्नी श्रीमुष्णे या च वर्तते जाता श्रमावः पुण्य वराह श्रमवारिणा। श्रीवराहस्वामिये नमः। विष्णोरङ्गुष्ठसंस्पर्शात् पुण्यता खलु जाह्नवी विष्णोः सर्वाङ्गसम्भूता नित्यपुष्करिणी शुभा। श्रीवराहस्वामिये नमः। महानदी सहस्रेण नित्यता सङ्गता शुभा शकृत् स्नात्वा विमुक्ताकः सत्योहादि हरेः पदम्। श्रीवराहस्वामिये नमः। तस्या आग्नेयपाके तु अश्वत्थशाययोदके स्नानं कृत्वा पिप्पलस्य कृत्वा शापि प्रदक्षिणम्। श्रीवराहस्वामिये नमः। दृष्ट्वा श्वेतवराहं च मासमेकं नयेत्यदि कालमृत्युं विनिर्जित्य श्रिया परमया युतः। श्रीवराहस्वामिये नमः। आदिव्याधि विनिर्मुक्तो ग्रहपीठा विवर्जितः उक्त्वा भोगाननेकां च मोक्षमन्दे व्रजे ध्रुवम्। श्रीवराहस्वामिये नमः। अश्वत्थमूलेर्घवारे नित्यपुष्करिणी तटे वराहकवचं जप्त्वा शतवारं जितेन्द्रियः। श्रीवराहस्वामिये नमः। क्षयामस्मारकुष्ठाद्यैः महारोगैः प्रमुच्यते वराहकवचं यस्तु प्रत्यहं पठते यति। श्रीवराहस्वामिये नमः। शत्रुपीठा विनिर्मुक्तो भूपतित्वमवाप्नुयात् लिखित्वा तारयेत्यस्तु बाहुमूले कलेतवा। श्रीवराहस्वामिये नमः। भूतप्रेतपिशाचाद्याः यक्षगन्धर्वराक्षसाः छत्रवोकारकर्माणो ये सान्ये विषचन्दवः नष्टदर्पा विनश्यन्ति विद्रवन्ति दिशो दशः। श्रीवराहस्वामिये नमः। श्रीपार्वती उवाच दद्ब्रीहि कवशं मह्यं येन गुप्तो जगत्त्रये। श्रीवराहस्वामिये नमः। सञ्चरे देववन्मर्त्यः सर्वशत्रुविभीषणः येनाप्नोति स साम्राज्यं तन्मे ब्रूहि सदाशिवः। श्रीवराहस्वामिये नमः। श्रीशङ्कर उवाच शृणु कल्याणि वक्ष्यामि वराहकवशं शुभं येन गुप्तो लभेन्मर्त्यो विजयं सर्वसम्पदम्। श्रीवराहस्वामिये नमः। अङ्गरक्षाकरं पुण्यं महापातकनाशनं
भूतेषु जयतं देवि शत्रुपीडा निवारणम् श्रीवराहस्वामिये नमः वराह कवचात् गुप्तो नाशुभं लभते नरः वराह कवचस्यास्य ऋषिर्ब्रह्मा प्रकीर्तितः श्रीवराहस्वामिये नमः छन्दोनुष्टुप् तदा देवो वराहो भूपरिग्रह प्रक्षाल्य पादपाणि च सम्यकाचं यवारिणा श्रीवराहस्वामिये नमः कृतस्वाङ्गकरन्यासः सपवित्र उदङ्मुखः ॐ भूर्भुवः सुवरिति नमो भूपतये विजः श्रीवराहस्वामिये नमः नमो भगवते पश्चात् वराहाय नमस्तथा एवं षठङ्गं न्यासं च न्यसेतङ्गुलिशुक्रमात् श्रीवराहस्वामिये नमः नमः श्वेतवराहाय महाकोलाय भूपते यज्ञाङ्गाय शुभाङ्गाय सर्वज्ञाय परात्मने श्रीवराहस्वामिये नमः शवद्दुण्डाय तीराय परब्रह्मस्वरूपिणे वक्रदंष्ट्राय नित्याय नमो दैर्नाभविक्रमात् श्रीवराहस्वामिये नमः अङ्गुलिषु न्यसेत् विद्वान् करपृष्ठस्थलेष्वपि ध्यात्वा श्वेतवराहं च पश्चान्मन्त्रमुदीरयेत् श्रीवराहस्वामिये नमः ॐ श्वेतं वराहवपुषं क्षितिमुत्तरन्तं शृङ्गारि सर्ववरदाभय युक्तबाहुं याये निजैश्च तनुभिः सकलैरुवेदं पूर्णं विभुं सकलवाञ्छितसिद्धयेजम् श्रीवराहस्वामिये नमः वराहः पूर्वतः पादु दक्षिणे दण्डकान्तकः हिरण्याक्ष हरः पादु पश्चिमे गदयायुतः श्रीवराहस्वामिये नमः उत्तरे भूमिहृत्पादु अतस्तात् वायुवाहनः ऊर्ध्वं पादु ऋषिकेशो दिग्विदिक्षु गदाधरः श्रीवराहस्वामिये नमः राधः पादु प्राजानाथ कल्पकृत् सङ्गमेवतु मध्याग्नि वज्रकेशस्तु सायाग्नि सर्वपूजितः श्रीवराहस्वामिये नमः प्रदोषे पादु पद्माक्षो रात्रौ राजीवलोचनः निचीन्द्र गर्वः पादु पादूषः परमेश्वरः श्रीवराहस्वामिये नमः अडव्यामग्रज पादु गमने गरुडासनः स्थले पादु महातेजाः जले पाद्वभवनीपतिः श्रीवराहस्वामिये नमः गृहे पादु गृहत्यक्ष पद्मनाभ पुरोवतु चिल्लिका वरदः पादु स्वग्रामे करुणाकरः श्रीवराहस्वामिये नमः रणग्रे दैत्यः पादु विषमे पादु चक्रभृत् रोगेषु वैद्यराजस्तु कोलो व्याधिषु रक्षतु श्रीवराहस्वामिये नमः तापत्रयात् तपोमूर्तिः कर्मपाशाश विश्वकृत् क्लेशकालेषु सर्वेषु पादु पद्मापदिर्विभुः श्रीवराहस्वामिये नमः हिरण्यगर्भः संस्तुत्यः पादौ पादु निरन्तरं कुल्पौ गुणाकरः पादु जङ्गे पादु जनार्दनः श्रीवराहस्वामिये नमः चाणूष जयकृत् पादु पादूरु पुरुषोत्तमः रक्ताक्षो जगने पादु कटिं विश्वं भरोवतु श्रीवराहस्वामिये नमः
वंशः सदा पादु सतीश्वरः इतीतं कवचं पुण्यं वराहस्य महात्मनः श्रीवराहस्वामिः नमः यः पठेत् शृणुयात् वापि तस्य मृत्युः विनश्यति तं नमस्यन्ति भूतानि पीताः साञ्चरिपाणयः श्रीवराहस्वामिः नमः राजतस्य भूयं नास्ति राजप्रंशो न जायते यन्नामस्मरणात् पीताः भूतवेतालराक्षसाः श्रीवराहस्वामिः नमः महारोगाश्च नश्यन्ति सत्यं सत्यं वदाम्यहं कण्ठे तु कवचं बद्ध्वा वन्द्या पुत्रवती भवेत् श्रीवराहस्वामिः नमः शत्रुसैन्यक्षयप्राप्तिः दुःखप्रशमनं तदा उत्पादद्धुर्निमित्तादि सुसिदारिष्टनाशनम् श्रीवराहस्वामिः नमः ब्रह्मविद्या प्रबोधं च लभते नात्र संशयः ऋग्वेदं कवचं पुण्यं आन्दादा परवीरः श्रीवराहस्वामिः नमः जित्वा तु साम्बरीं मायां दैत्येन्द्रानवतीक्षणात् कवचेनावृतो भूत्वा देवेन्द्रो अभिशुरारिः श्रीवराहस्वामिः नमः भूम्योपदिष्टकवच धारणान्नरगोऽपि च सर्वापत्यो जयी भूत्वा महतीं कीर्तिमाप्तवान् श्रीवराहस्वामिः नमः अश्वत्थमूलेर्गवारे नित्यपुष्करिणीतटे वराहकवचं जप्त्वा शतवारं पठे यति श्रीवराहस्वामिः नमः अपूर्वराज्यसम्प्राप्तिं नष्टस्य पुनरागमं लभतेनात्र सदेहः सत्यमेदन् मयोदितम् श्रीवराहस्वामिः नमः जप्त्वा वराहमन्त्रं तु लक्षमेकं निरन्तरं दशांशं दर्पणं होमं पायसेन कृतेन च श्रीवराहस्वामिः नमः कुर्वन्ति कालसन्ध्यासु कवचेनावृतो यति भूमण्डलाधिपत्यं च लभते नात्र संशयः श्रीवराहस्वामिः नमः इदमुक्तं मया देवी गोपनीयं दुरात्मनां वराहकवचं पुण्यं संसारार्णवतारकम् श्रीवराहस्वामिः नमः महापातककोटिघ्नं भुक्तिमुक्तिफलप्रदं वाष्यं पुत्राय शिष्याय सद्वृताय सूदीमदेत् श्रीवराहस्वामिः नमः श्रीशुतः इति पत्युर्वशः श्रुत्वा देवी सन्दुष्टमानसा विनायकगुहौ पुत्रौ प्रभेतद्वौ सुरार्चितौ श्रीवराहस्वामिः नमः कवचस्य प्रभावेन लोकमाता च पार्वती यैदं शृणुयान्नित्यं यो वा पठति नित्यशः श्रीवराहस्वामिः